इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। उपराष्ट्रपतिना जगदीप धनखड़ेन अस्माकं संविधानम् अस्माकं सम्मानम् इत्यभियानस्य शुभारम्भो विहितः। अभियानमिदं भारतीय गणतन्त्रस्य पादोनशतवर्षपूर्तौ अद्य नवदिल्ल्यां समारब्धम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वीय निवासस्थाने गणतन्त्र दिवसस्य प्रदर्शन्याः कलाकारैः नेशनल कैडेट कोर इत्यस्य अभ्यर्थिभिः राष्ट्रिय सेवा योजनायाः स्वयंसेवकैश्च सह साक्षात्कारम् अकरोत्। राष्ट्रिय बालिका दिवसावसरे प्रधानमन्त्रिणा नरेन्द्र मोदिना बालिकानाम् अदम्य भावनया सह समुपलब्धीनां प्रशंसा कृता। अमेरिका यूके इत्येताभ्यां राष्ट्राभ्यां यमनदेशैः हौसी इत्यस्य संस्थानं विरुध्य संयुक्ताक्रमणस्य एका नूतना श्रृंखला समारब्धा अस्ति। अपि च भारतीय टेनिस क्रीडकः रोहन बोपन्ना पुरुष युगल वर्गे उन्नततमस्थानधर्ता सर्वाति आयुष्मान क्रीडकः सञ्जातोऽस्ति। अथ वार्ताः विस्तरेण। उपराष्ट्रपतिना जगदीप धनखड़ेन अस्माकं संविधानम् अस्माकं सम्मानम् इत्यभियानस्य शुभारम्भो विहितः। अभियानमिदं भारतीय गणतन्त्रस्य पादोनशतवर्षपूर्तौ अद्य नवदिल्ल्यां समारब्धम्। श्री धनखड़ेन अवसरेऽस्मिन् प्रोक्तं यत् राष्ट्रं तान् नायकान् स्मरति ये विस्मृताः आसन्। तेनोक्तं यत् देशवासिभिः भारतं नव्यावतरणे दृश्यते। भारतं विश्वस्य पञ्चमी सर्वातिबृहत्तमा अर्थव्यवस्था सञ्जाता अस्ति। शीघ्रमेव हि च तृतीयतमं स्थानं धारयिष्यति। तेनोक्तं यत् आसंसारं भारताभिमुखम् अस्ति। श्रीमता धनखड़ेन प्रोक्तं यत् देशवासिनः परं प्रतिभाशालिनः सन्ति। तेषां कृते च न किमपि असम्भवम् अस्ति। अवसरेऽस्मिन् विधि सेवानां परिधिं वरिवर्ध्य पक्त्यान्तं स्थितं जनं यावत् प्रापणाय महत्वपूर्णोपक्रमः न्याय सेतु इत्यस्यापि शुभारम्भो विहितोऽस्ति। यस्मिन् सर्वेभ्यः न्यायः प्रति गृहे न्यायः, नव भारतं नव संकल्पः, विधि जागृति अभियानादृशाः उपक्रमाः अपि सम्मिलिताः सन्ति। विधिमन्त्रिणा अर्जुन राम मेघवालेन उक्तं यत् अद्यतनीयस्य अभियानस्य मुख्योद्देश्यम् अस्ति सर्वान् नागरिकान् यावत् न्यायस्य सम्प्राप्तेः वरिवर्धनं च। तेनोक्तं यत् संविधाने सर्वेषां समस्यानां समाधानम् अस्ति। संविधानस्य आधारेणैव हि त्रिशाब्दिक विवाहोच्छेदाद्यः सामाजिक कुप्रथाः समापिताः, अनुच्छेद 77 निरसिताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना 75तमं गणतन्त्र दिवसं विशिष्टम् इति सम्बोधयता उक्तं यत् अस्य वर्षस्य पथ सञ्चलनं महिलाभ्यः समर्पितम् अस्ति। राष्ट्रिय बालिका दिवसस्यावसरे बालिकानां भूमिकायाः प्रशंसां कुर्वता प्रधानमन्त्रिणा उक्तं यत् समाजे देशे च परिवर्तनोपयोगी परिवर्तनम् आनेतुं बालिकाः समक्षाः सन्ति इति। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वीय निवासस्थाने प्रदर्शन्याः कलाकारैः नेशनल कैडेट कोर इत्यस्य अभ्यर्थिभिः राष्ट्रिय सेवा योजनाया स्वयंसेवकैश्च सह साक्षात्कारम् अकरोत्। प्रधानमन्त्री मोदी 25 देशेभ्यः युव विनिमय कार्यक्रमस्य कैडेट जनान् समेत्य गणतन्त्र दिवसस्य जनजातीय अतिथिभिः सहापि अमिलत्। प्रधानमन्त्रिणा देशस्य विकासे यूनां महत्वम् इत्यस्मिन् प्रकाशं प्रक्षेपयता उक्तं यत् अमृतकाले यूनाम् ऊर्जा देशं नूतन दिशां प्रदास्यति। प्रधानमन्त्रिणा देशस्य प्रगतौ जननायकस्य कर्पूरी ठाकुरस्य योगदानस्यापि प्रशंसा कृता। अपि च उक्तं यत् जननायकस्य जीवनं सर्वेषां कृते प्रेरणास्पदं वर्तते, येन स्वजीवनं निर्धनानां वञ्चितानां च उत्थानाय समर्पितम् इति। नवदिल्ल्याः कर्तव्यपथे गणतन्त्र दिवसे प्रायः 26 झांकी इत्याख्याः आकृतयः भागं गृह्णन्ति। राज्येभ्यः केन्द्रशासितराज्येभ्यश्च 16
मन्त्रालयेभ्यः विभागेभ्यः संस्थाभ्यश्च दशरथप्रदर्शन्याः कर्तव्यमार्गे पथसञ्चलनं करिष्यन्ति। तेषु राज्येषु अरुणाचलप्रदेशः, हरियाणा, मणिपुरः, मध्यप्रदेशः, ओडिशा, छत्तीसगढ़ः, राजस्थानं, महाराष्ट्रम्, आन्ध्रप्रदेशः, लद्दाखः, तमिलनाडुः, गुजरातः, मेघालयः, झारखण्डः, उत्तरप्रदेशः, तेलङ्गानाश्चादयः सन्ति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्रधानमन्त्रिणा नरेन्द्रमोदिना बालिकानाम् अदम्य भावनया सह समुपलब्धीनां प्रशंसा कृता। एकस्मिन् सञ्चारतन्त्रजाले प्रसारिते सन्देशे प्रधानमन्त्रिणा लिखितं यत् सर्वेपि जनाः सर्वेषु क्षेत्रेषु बालिकानां समृद्धिक्षमतां जानन्ति। प्रधानमन्त्रिणा अग्रे उक्तं यत् प्रत्येकस्यां बालायाम् एक परिवर्तन निर्मात्री वसति, या हि देशं समाजं च परिष्करोति। प्रधानमन्त्रिणा उक्तं यत् गत दशकात् प्रशासनम् एकस्य एतादृशस्य राष्ट्रस्य निर्माणाय नैकविधप्रयासान् समाचरति, यत्र प्रत्येकस्यै बालायै प्रशिक्षणस्य, वरिवर्धनस्य, प्रस्फुटनस्य च अवसराः प्रदास्यन्ते। अमेरिका, यूके इत्येताभ्यां राष्ट्राभ्यां यमन देशस्य हौसी इत्यस्य संस्थानं विरुध्य संयुक्ताक्रमणस्य एका नूतना श्रृंखला समारब्धा अस्ति। एतानि आक्रमणानि ऑस्ट्रेलिया, बहरीन, कनाडा, नीदरलैंड च देशानां समर्थनेन सह क्रियन्ते। एतानि आक्रमणानि अष्टानां हौशी इत्यस्य स्थानानाम् उपरि आसन्। तत्र कारणं च आसीत् यत् एतैः उपद्रविभिः रक्तसागरक्षेत्रस्य सीम्नः उल्लङ्घनेन सह तत् वाणिज्य गतिविधिषु लग्नानां जलपोतवाहनानाम् उपरि आक्रमणञ्चादयः कृताः। ईरान समर्थिताः हौसी इत्येतानि जलचर बृहद्वाहनानि लक्ष्यीकुर्वन्तः आसन्, येषां विषये उच्यते यत् एतानि इस्राएलेन पश्चिमी देशैश्च सह सम्बन्धानि सन्तीति। जनवरी मासस्य 11 दिनाङ्कतः यूके, यूएस इत्येताभ्याम् आक्रमणाभियानं समारब्धम्। अनेकविधा हानि हौशी इत्यस्य सञ्जातम् अस्ति। रक्षा विशेषज्ञेन शीलकान्त शर्मणा आकाशवाणीं प्रोक्तं यत् भारतं सर्वामपि गतिविधिं निकषा प्रेक्षते, यदावश्यकी भविष्यति तच्च समाचरिष्यति। भारतीय टेनिस क्रीडकः रोहन बोपन्ना पुरुषयुगलवर्गे उन्नततमस्थानधर्ता सर्वाति आयुष्मान् क्रीडकः सञ्जातोऽस्ति। सः सम्प्रति 43 वर्षीय अस्ति। अनेन क्रीडकेन ऑस्ट्रेलिया देशीयेन मैथ्यू एडवर्डेन इत्यनेन सह सम्मिल्य ऑस्ट्रेलिया ओपन्स इत्यस्याः स्पर्धायाः उपान्त्यचक्रे अर्जेंटीना देशस्य युगलं 6-7 इत्याङ्कान्तरालाभ्यां पराजितम्। स्पर्धायाः अन्तिमदिनं यावत् श्रीबोपन्ना 30-300 वर्षीयः भविष्यति। सश्च 40 वर्षाधिकेभ्यः क्रीडकेभ्यः प्रेरयिष्यति। अन्ते मुख्यवार्ताः पुनरेकवारम्। उपराष्ट्रपतिना जगदीप धनखड़ेन अस्माकं संविधानम् अस्माकं सम्मानम् इत्यस्याभियानस्य शुभारम्भो विहितः। अभियानमिदं भारतीय गणतन्त्रस्य पादोनशतवर्षपूर्तौ अद्य नवदिल्ल्यां समारब्धम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य स्वीय निवासस्थाने गणतन्त्र दिवसस्य प्रदर्शन्याः कलाकारैः नेशनल कैडेट कोर इत्यस्य अभ्यर्थिभिः राष्ट्रिय सेवा योजनायाः स्वयंसेवकैश्च सह साक्षात्कारम् अकरोत्। इति वार्ताः।